इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सिमवालः। आदौ मुख्यवार्ताः। विदेशमन्त्रालयः अद्य प्रोक्तवान् यत् यमने निमिषाप्रिया प्रकरणं संवेदनशील विषयः अस्ति। भारतसर्वकारः च अस्मिन् प्रकरणे यथासम्भवं साहाय्यं प्रदास्यति। इन्दौरनगरं पुनः एकवारं निरन्तरम् अष्टमे वर्षे भारतस्य स्वच्छतमनगरस्य उपाधिम् अध्यगच्छत्। सूरतनगरं च द्वितीयस्थानं प्राप्नोत्। राष्ट्रपतिना द्रौपदी मुर्मुवर्यया 78 स्वच्छसर्वेक्षणपुरस्काराः प्रदत्ताः। केन्द्रीयमन्त्री डॉ जितेन्द्र सिंह अद्य प्रोक्तवान् यत् विगतेषु 11 वर्षेषु सर्वकारेण न्यूनातिन्यूनाः 1600 नियमाः समाप्ताः, ये नागरिककेन्द्रिताः न आसन्। भारतीय ऋतुविज्ञान विभागेन अद्य मध्यप्रदेशस्य उत्तरप्रदेशस्य च केषुचित् भागेषु प्रचण्डवृष्टेः रेड अलर्ट इति रक्तवर्णीया सञ्चेतना प्रसारितास्ति। अद्य आन्ध्रप्रदेशस्य केरलनगरस्य लक्षद्वीपस्य च एकान्तस्थानेषु प्रचण्डवायोः सम्भावना विद्यते। अपि च चतुरङ्गक्रीडायां फ्रीस्टाइल ग्रैंड स्लैम इत्यस्मिन् भारतस्य ग्रैंड मास्टर इति सर्वोत्कृष्ट क्रीडकः आर प्रज्ञानन्दः लॉस वेगस इत्यत्र कार्लसन मैग्नस इत्येतं पराजित्य उपान्त्यचक्रे प्राविशत्। अथ वार्ताः विस्तरेण। विदेशमन्त्रालयः अद्य प्रोक्तवान् यत् यमने निमिषाप्रिया प्रकरणं संवेदनशील विषयः अस्ति। भारतसर्वकारः च अस्मिन् प्रकरणे यथासम्भवं साहाय्यं प्रदास्यति। मन्त्रालयस्य प्रवक्ता रणधीर जायसवालः अद्य अपराह्ने नवदिल्ल्यां प्रसारमाध्यमान् सम्बोधयन् प्रोक्तवान् यत् भारतेन विधिसाहाय्यं प्रदत्तम् अस्ति। सहैव परिवारस्य सहायतायै एकस्य अधिवक्तृणः नियुक्तिः अपि कृता अस्ति। सः प्रोक्तवान् यत् सर्वकारः एतत् प्रकरणं निराकर्तुं स्थानीयैः अधिकारिभिः परिवारस्य सदस्यैः च सह निरन्तरं सम्पर्कं स्थापयति। मन्त्रालयस्य प्रवक्ता अकथयत् यत् यमने स्थानीयैः अधिकारिभिः निमिषायाः अस्य मासस्य 16 दिनाङ्के निर्धारितस्य न्यायिकदण्डस्य स्थगनं कृतमस्ति। सः प्रोक्तवान् यत् दिल्ली अस्मिन् प्रकरणे निरन्तरं समीक्षति, यथासम्भवं साहाय्यं च प्रयच्छति। इन्दौरनगरं पुनः एकवारं निरन्तरम् अष्टमे वर्षे भारतस्य स्वच्छतमनगरस्य उपाधिम् अध्यगच्छत्। केन्द्रसर्वकारस्य वार्षिक स्वच्छता सर्वेक्षणे सूरतनगरं द्वितीयं स्थानं, नवी मुम्बईनगरं च तृतीयस्थानं प्राप्नुताम्। स्वच्छ सर्वेक्षणस्य नवमस्य संस्करणस्य पुरस्काराः अद्य नवदिल्ल्याम् आयोजिते समारोहे राष्ट्रपतिना द्रौपदी मुर्मुवर्यया प्रदत्ताः। अस्मिन् अवसरे प्रवोचन्ती राष्ट्रपतिवर्या प्रकाशितवती यत् स्वच्छता विकसित भारतं लक्ष्यम् इत्यस्य महत्वपूर्ण विषयाणाम् अन्यतमा वर्तते। सहैव सा भारतं स्वच्छं, स्वस्थं, विकसितं च कर्तुं देशवासिभ्यः आग्रहं कृतवती। स्वच्छता से जुड़े प्रयासों के आर्थिक पहलू होते हैं, सांस्कृतिक आयाम होते हैं तथा भौगोलिक पक्ष भी होते हैं। मुझे विश्वास है बहुआयामी तथा समग्र दृष्टि के साथ संचालित स्वच्छ भारत मिशन भी सभी देशवासी मजबूती से भागीदारी करेंगे। सुविचारित और दृढ़ संकल्पों के साथ सभी देशवासी वर्ष 2047 तक जिस विकसित भारत का निर्माण करेंगे, उसी दिशा में हम जा रहे हैं। 3-10 लक्षपर्यन्तं जनसंख्यायुतानां नगराणां वर्गे नोएडानगरं स्वच्छतमं नगरम् इति रूपेण समुद्भूतम्। तदनन्तरं चण्डीगढ़ मैसूरुनगरे स्तः। 10 लक्षतः अधिक जनसंख्यायुतानां नगराणां वर्गे अहमदाबादनगरं प्रथमं स्थानं प्राप्नोत्। कार्यक्रमे विविधवर्गेषु आहत्य 78 पुरस्काराः प्रदत्ताः। अस्मिन् वर्षे 4 वर्गेषु पुरस्काराः प्रदत्ताः, यथा सुपर स्वच्छ लीग नगराणि, 5 भिन्न जनसंख्या वर्गेषु शीर्षत्रयं स्वच्छतमानि नगराणि च। स्वच्छ सर्वेक्षणम् इत्यस्मिन् मध्यप्रदेशस्य 8 नगराणि विविधवर्गेषु पुरस्कारान् प्राप्नुवन्। इन्दौरनगरं निरन्तरम् अष्टमवारं देशस्य स्वच्छतमं नगरम् अभवत्। सुपर स्वच्छ लीग इत्यस्मिन् वर्गे एतत् प्रथमं स्थानं प्राप्नोत्। स्वच्छता पुरस्कारस्य घोषणायाः अनन्तरं नगरे उत्सवस्य वातावरणम् अस्ति। जनाः परस्परम् अभिनन्दनं कुर्वतः सन्ति। स्वच्छतमेषु नगरेषु भोपालनगरं द्वितीयं स्थानं प्राप्नोत्। एतदतिरिच्य उज्जैन, बुधनी, देवास, शाहगंज, जबलपुर, ग्वालियर चेत्यादीनि नगराणि विभिन्नेषु वर्गेषु पुरस्कारान् प्राप्नुवन्। इन्दौरनगरस्य महापौरः पुष्यमित्रभार्गवः नागरिकाणाम् अभिनन्दनं विधाय सर्वेषां स्वच्छता मित्राणां स्वागतार्थं तेषाम् आह्वानं कृतवान्।
संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। केन्द्रीय मन्त्री डॉक्टर जितेन्द्र सिंहः अद्य प्रोक्तवान् यत् विगतेषु 11 वर्षेषु सर्वकारेण न्यूनातिन्यूनाः 1600 नियमाः समाप्ताः, ये नागरिककेन्द्रिताः न आसन्। अद्य अपराह्ने भुवनेश्वरे केन्द्रसर्वकारस्य ओडिशा सर्वकारस्य च प्रशासनिक संशोधन लोक समाधान विभागद्वारा संयुक्तरूपेण सुशासन प्रथा इत्यस्मिन् विषये आयोजितस्य दिवसद्वयस्य राष्ट्रिय सम्मेलनस्य उद्घाटनं कुर्वन् डॉक्टर सिंहः पारदर्शितया भ्रष्टाचार विरोधोपायै सुव्यवस्थित प्रशासनेन च नागरिकाणां जीवनं सरलं कर्तुं सुशासने बलम् अयच्छत्। ऋतुविज्ञान विभागेन अद्य मध्यप्रदेशस्य उत्तरप्रदेशस्य च केषुचित् भागेषु प्रचण्डवृष्टेः रेड अलर्ट इति रक्तवर्णीया सञ्चेतना प्रसारितास्ति। आगामि दिनत्रयाणां कृते केरल माहे दक्षिण कर्णाटक आन्तरिक क्षेत्राणां कृते ऑरेंज अलर्ट इति नारंग वार्णिकी सञ्चेतना प्रसारितास्ति। अद्य आन्ध्रप्रदेशस्य केरलस्य लक्षद्वीपस्य च एकान्त स्थानेषु प्रचण्डवायोः सम्भावना अपि विद्यते। केरलराज्ये कासरगोड, कन्नूर, वायनाड, कोझिकोड इत्यादीनां जनपदानां कृते ऑरेंज अलर्ट इति नारंगवर्णीया सञ्चेतना, अन्येषां मण्डलानां च कृते येल्लो अलर्ट इति पीतवर्णीया सञ्चेतनापि निर्गतास्ति। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अद्य राजस्थानस्य जयपुरनगरं निकषा समायोजिते सहकारिता एवं आजीविका उत्सव इत्यस्मिन् कार्यक्रमे भागम् अभजत्। श्री शाहः आरक्षिस्थात्राणि, सशस्त्रबलसैनिकानां वाहकान् प्रशिक्षणं च उद्देश्य उपयुज्यमानानां 100 नवीनवाहनानां हरितध्वजोत्थापनेन सह लोकार्पणं कृतवान्। तेन विभिन्न योजनानां लाभार्थिभ्यः प्रमाणपत्राणि, चेक इति धनाहरण पत्राणि च वितरितानि। सहैव सहयोगस्य विभिन्न आधारभूत संरचनानां परियोजनाः समुद्घाटिताः। श्री शाहः श्री अन्न इत्यस्य प्रचाराय विश्वस्य बृहत्तमायाः अनाजभण्डारण योजनायाः अन्तर्गतं निर्मितानां 24 भण्डारकेन्द्राणां, बाजरा इत्यस्य 64 केन्द्राणां च उद्घाटनम् अकरोत्। कार्यक्रमं सम्बोधयन् श्री शाहः प्रोक्तवान् यत् सहकारिता समितिभिः विगतेभ्यः 100 वर्षेभ्यः देशस्य विकासे महत्वपूर्णं योगदानम् अयच्छत्। सः प्रोक्तवान् यत् आगम्यमानानि 100 वर्षाणि सहकारिता समितीनां सन्ति। सः प्रोक्तवान् यत् 98% ग्रामीणक्षेत्रेषु सहकारी समितीनां सक्रिय भूमिका अस्ति। 8,50,000 कोऑपरेटिव के माध्यम से 31 करोड़ लोग सहकारिता से जुड़े हैं और नरेंद्र मोदी जी ने सहकारिता मंत्रालय की स्थापना की। 4 साल के अंदर हमने 61 इनिशिएटिव के माध्यम से सहकारिता को मजबूत करने का काम किया है। 2 लाख नए पैक्स बनाने का काम शुरू हो गया है, उसमें से 40,000 पैक्स बना लिए गए। केन्द्रीय मार्ग परिवहन राज्यमन्त्री नितिन गडकरी प्रोक्तवान् यत् वर्षान्तं यावत् देशस्य आपूर्ति प्रबन्धनस्य मितिः अपचित्य 9% भविष्यति। अद्य नवदिल्ल्याम् एकस्य प्रसारमाध्यमस्य कार्यक्रमं सम्बोधयन् श्री गडकरी प्रोक्तवान् यत् आपूर्ति व्ययस्य अपचित्या भारतस्य निर्याते 1.5% वृद्धिः भविष्यति। सः प्रोक्तवान् यत् निर्यात वृद्धिना अधिकाधिकाः आजीविकावसराः समुत्पत्स्यन्ते। सहैव आत्मनिर्भर भारतं प्रति वयम् अग्रे सरिष्यामः। मन्त्रिवर्यः एतदपि प्रकाशितवान् यत् सर्वकारः वायुध्वनि जल जीवाश्मेधनानां प्रदूषणात् मुक्त भारतस्य अभियाने अस्ति। चतुरंग क्रीडायां फ्रीस्टाइल ग्रैंड स्लैम इत्यस्मिन् भारतस्य ग्रैंड मास्टर इति सर्वोत्कृष्ट क्रीडकः आर प्रज्ञानन्दः लॉस वेगस इत्यत्र कार्लसन मैग्नस इत्येतं पराजित्य उपान्त्यचक्रे प्राविशत्। इति वार्ताः।